श्वेते वृषे समारूढ़ा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जेरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्रे धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वरदं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मे ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मा त्रिनेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जेरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्रे धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वरदं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मे ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मा त्रिनेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जेरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं
कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहं सुखशान्तिदात्रे धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम् त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वरदं चैतन्यमयी महागौरी प्रणमाम्यहम् ओंकारः पातु शीर्षो मे ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मा त्रिनेत्रं घ्राणो कपोत चिबुको फट् पातु स्वाहा मां सर्ववदनो वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजे पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जेरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहं सुखशान्तिदात्रे धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम् त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वरदं चैतन्यमयी महागौरी प्रणमाम्यहम् ओंकारः पातु शीर्षो मे ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मा त्रिनेत्रं घ्राणो कपोत चिबुको फट् पातु स्वाहा मां सर्ववदनो वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजे पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जेरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहं सुखशान्तिदात्रे धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम् त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वरदं चैतन्यमयी महागौरी प्रणमाम्यहम् ओंकारः पातु शीर्षो मे ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मा त्रिनेत्रं घ्राणो कपोत चिबुको फट् पातु स्वाहा मां सर्ववदनो वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा
महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जेरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुरवेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्रे धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वरदं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मे ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मा त्रिनेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जेरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुरवेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्रे धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वरदं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मे ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मा त्रिनेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जेरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुरवेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्रे धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वरदं चैतन्यमयी
महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मे ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मा त्रिनेत्रं घ्राणो कपोत चिबुको फट् पातु स्वाहा मां सर्ववदनो। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जेरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्रे धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वरदं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मे ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मा त्रिनेत्रं घ्राणो कपोत चिबुको फट् पातु स्वाहा मां सर्ववदनो। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जेरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्रे धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वरदं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मे ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मा त्रिनेत्रं घ्राणो कपोत चिबुको फट् पातु स्वाहा मां सर्ववदनो। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जेरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं
कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम् सुखशान्तिदात्रे धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम् त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वरदं चैतन्यमयी महागौरी प्रणमाम्यहम् ओंकारः पातु शीर्षो मे ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मा त्रिनेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजे पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जेरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम् सुखशान्तिदात्रे धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम् त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वरदं चैतन्यमयी महागौरी प्रणमाम्यहम् ओंकारः पातु शीर्षो मे ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मा त्रिनेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजे पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जेरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम् सुखशान्तिदात्रे धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम् त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वरदं चैतन्यमयी महागौरी प्रणमाम्यहम् ओंकारः पातु शीर्षो मे ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मा त्रिनेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा
महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जेरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्रे धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वरदं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मे ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मा त्रिनेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जेरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्रे धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वरदं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मे ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मा त्रिनेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जेरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्रे धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वरदं चैतन्यमयी
महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मे ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मा त्रिनेत्रं घ्राणो कपोत चिबुको फट् पातु स्वाहा मां सर्ववदनो। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जेरहारकेयूरकिङ्किणीं रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्रे धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वरदं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मे ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मा त्रिनेत्रं घ्राणो कपोत चिबुको फट् पातु स्वाहा मां सर्ववदनो। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जेरहारकेयूरकिङ्किणीं रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्रे धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वरदं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओंकारः पातु शीर्षो मे ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मा त्रिनेत्रं घ्राणो कपोत चिबुको फट् पातु स्वाहा मां सर्ववदनो। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जेरहारकेयूरकिङ्किणीं रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं
कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम् सुखशान्तिदात्रे धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम् त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वरदं चैतन्यमयी महागौरी प्रणमाम्यहम् ओंकारः पातु शीर्षो मे ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मा त्रिनेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थितां अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजे पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जेरहारकेयूरकिङ्किणीं रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम् सुखशान्तिदात्रे धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम् त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वरदं चैतन्यमयी महागौरी प्रणमाम्यहम् ओंकारः पातु शीर्षो मे ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मा त्रिनेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थितां अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजे पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जेरहारकेयूरकिङ्किणीं रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम् सुखशान्तिदात्रे धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहम् त्रैलोक्यमङ्गलं त्वं हि तापत्रयहारिणीं वरदं चैतन्यमयी महागौरी प्रणमाम्यहम् ओंकारः पातु शीर्षो मे ह्रीं बीजं मा हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मा त्रिनेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो